हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावः तां वावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहमश्वपूर्वां रथमद्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपवये श्रीर्वां देवी युगतां कां स्वस्मितां हिरण्यप्राकाराम् आद्रां तलप्तिं तृप्तां तर्पयन्तीं पद्मे सुतां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसज्ज्वलन्तीं श्रियं लोके देवज्येष्ठामुदारां तां प्रकृतिं शरणं प्रपद्ये अलक्ष्मीर्विनश्यतां तां वृणोमि आदित्यवर्णतपसो दिजातो वनस्पते सवृक्षोतविलोह तत्सबलानि तपसा दन्तुमायन्तराय्याश्च वाह्य लक्ष्मी उपैतुमां देवसखः कीर्तिश्रवणनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमरग्नं ददातु मे क्षुद्विवासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यव भूतमसमृद्धिं च सर्वां निरुणतविग्रहात् जमदद्वारां दुराधर्षां नित्यपुष्टां करीगिणीमीश्वरीं सर्वभूतानां तामिहोपवये श्रियम्